ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूर मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कणत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राज धलिकस्थलशोभिता मुखचन्द्रकलाङ्काभ मृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरिवाह चलन्मीनाबलोचना नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणबासुरा कदम्बमञ्जरीकृत कर्णपूरमनोहरा ताटङ्कयुगलिभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभावी कपोलभू नवविद्रुमबिम्बश्री न्यक्कारीरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षी दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्सितकच्छपी मण्डस्मितप्रभापूर मज्जत्कामेशमानसा अनाकलितसादृश्य चिबुकश्रीविराजिता कामेशबद्धमाङ्गल्य सूत्रशोभितकन्दरा कनकाङ्गदकेयूर कमनीयभुजान्विता रत्नग्रैवेयचिन्ताक लोलमुक्ताफलान्विता कामेश्वरप्रेमरत्न मणिप्रतिपणस्तनी नाभ्यालवालरोमाली लताफलकुचद्वयी लक्ष्यरोमलताधारता समुन्नेयमध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया अरुणारुणकौसुम्ब वस्त्रभस्वत्कटीतटी रत्नकिङ्किणिकारम्य रशनाधमभूषिता कामेशज्ञातसौभाग्य मार्दवोरुद्वयान्विता माणिक्यमुकुटाकार जानुद्वयविराजिता इन्द्रगोपपरीक्षिप्त स्मरतु नाभजग्मिका गूढगुल्फाकूर्मपृष्ठा जयिष्णुप्रपदान्विता नकद्धीति सञ्चन्न नमज्जनतमो गुणा पदद्वयप्रभाजाल पराकृतसरोरुहा सिञ्जानमणिमञ्जीर मण्डितश्रीपदाम्बुजा मराळीमण्डगमना महालावण्यशेवदी सर्वारुणनवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवीसंस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी। देवर्षिगणसङ्घाट स्तूयमानात्मवैभवा। भण्डासुरवधो युक्त शक्तिसेनसमन्विता। सम्पत्करी समारूढ सिन्दूरव्रजसेविता। अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुधपरिष्कृता। ध्येयचक्ररथारूढ मन्त्रिणी परिसेविता। गिरिचक्ररथारूढ दण्डनाथा पुरस्कृता। ज्वालामालिनिकाक्षिप्त वह्निप्राकारमध्यगा। बण्डसैन्यवधो युक्त शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोप निरीक्षणसमुत्सुका। भण्डपुत्रवधो युक्त बालाविक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विशङ्गवदतोषिता। विशुक्रप्राणहरण वाराही वीर्यनन्दिता। कामेश्वरमुखलोक कल्पितश्रीगणेश्वरा। महागणेशनिर्भिन्न विघ्नयन्त्रप्रहर्षिता। भण्डासुरेन्द्रनिर्मुक्त शस्त्रप्रत्यस्त्रवर्षिणी। कराङ्गुलीनकोत्पन्न नारायणदशाकृति। महापाशुपतस्त्राग्नि निर्दग्धासुरसैनिका। कामेश्वरास्त्रनिर्दग्ध सभण्डासुरशून्यका। ब्रह्मोपेन्द्रमहेन्द्रादि देवसंस्तुतवैभवा। हरनेत्राग्निसन्दग्ध कामसञ्जीवनौषधी। श्रीमद्वाग्भवकूटैक स्वरूपमुखपङ्कजा। कण्ठदा कटिपर्यन्त मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यदो भगदारिणी। मूलमन्त्रात्मिका मूला कूटत्रयकलेबरा। कुलामत्रैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचारतत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी। सहस्राराम्बुजारूढा सुधासारविवर्षिणी। तटिल्लता समरुचि षट्चक्रोपरि संस्थिता। महाशक्तिकुण्डलिनी विसतन्तुतनीयसी। भवानी भावनागम्या भवारण्यकुटारिका। भद्रप्रिया भद्रमूर्ति भक्तसौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा। शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिबानना। शाथोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। नीरघारागमतनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममताहन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निसंशया संशयग्नि निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमतनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टधूरा दुराचारा शमनिदोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समनाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि। माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। महारूपा महापूज्या महापाटकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारती। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डवसाक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्यपचराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागः समप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानगणरूपिणी। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। विश्वरूपा जगरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्रज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्तृगोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानाकरीश्वरी। सदाशिव अनुग्रहदा पञ्चकृत्यपारायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभः सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। अब्राह्मकीटजननी वर्णाश्रमविदायिनी। निजज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरी कृतपादाब्जदुलिका। सकलागमसन्दोह शुक्तिसम्पूतमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपविवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणीरस्या रणत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसग्नी रामा रमणलम्पता। काम्या कामकलारूपा कदम्बकुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरिप्रिया। वरदा वामनयना। वारुणी मदविह्वला विश्वादिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमायाविलासिनी क्षेत्रस्वरूपक्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारोजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृतशेषपाषण्डा सदाचारा प्रवर्तिका तापत्रयत्नी सन्तप्त समाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमुद्या तमोपहा चितिस्तत्पद्लक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्मद्यानन्दसन्तति पराप्रत्यक्षितिरूपा पश्यन्ती परदेवता मध्यमा वैकारिरूपा भक्तमानसहंसिका कामेश्वरप्राणनादि कृतज्ञा कामपूजिता शङ्कररससम्पूर्णा जया जलान्धरस्थिता ओड्यानपीतनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडाशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयना कुमुदालक्तकौमुदी भक्तहार्दत्तमोभेद भानुमद्भानुसन्तति शिवधूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचमगोचरा चित्शक्ति चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृति सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सिंहमहिमा नित्या यौवना मदशालिनी मद्गूर्णती रक्ताक्षी मदपाटलगन्धभो चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी कुलकुण्डालया कौला मार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृती शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुभ्रू शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना कट्काङ्गादिप्रहरणा वदनैकसमन्विता पायसनप्रिया त्वस्ता पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया दंशोज्ज्वला अक्षमालादि धरा रुधिरसंस्थिता कालरात्र्यादिशक्त्यौघ वृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता ढामार्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गूढा न प्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाधायुधसम्पन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यानसक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रस्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्राधनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनीरूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ला संस्थिता सर्वतोमुखी सर्वोदनप्रीतिचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वदा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमाजार्चिता बन्धा मोचनी बन्धुरालका विमर्शरूपिणी विद्या वियधादि जगत्प्रसू सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितामुखी धाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधि नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञानगणरूपिणी माद्विपानलसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणालमृदुधोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडाक्षरिविद्या त्रिकोटा कामकोटिका कटाक्षकिङ्करीभूत कमलाकोटिसेविता क्षिरस्थिता चन्द्रनिभा बलस्त्रेन्द्रधनुप्रभा हृदयस्तारविप्रज्ञा त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी धरान्धोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभू देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृति अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा क्लींकारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिर्त्रिदशेश्वरी। त्रयक्षरी दिव्यगन्धाद्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपमुद्रार्चिता लीला कृप्तब्रह्माण्डमण्डला। आदृश्यदृश्यरहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दयुगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदा सद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्राविदायिनी। एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दबलिप्रिया। भाषारूपा बृहत्सेना भावाभावविवर्जिता। सुकाराद्या शुभकरी शोभना सुलभागती। राजराजेश्वरी राज्या धायिनी राज्यवल्लभा। राजत्कृपा राजपीठा निवेशितनिजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्य सन्दसागरमेकला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता। सम्प्रदयेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मित्ता जगदिष्टाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवधावसुधावृष्टि पापारण्यदवानला। दौर्भाग्यतुलवातुला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्ता चित्तकेकी घनागना। रोगपर्वतदम्बोले मृत्युधारुकुटारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डा मुण्डासुरनिषोदिनी। क्षराशरात्मिका सर्व लोकेशी विश्वदारिणी। त्रिवर्गदात्री सुभगा त्रयम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृति। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुरादर्शा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवराध्या मन्त्रिणी न्यस्तराज्यदू। त्रिपुरेशी जयत्सेना नैस्त्रैगुण्यपरापरा। सत्यज्ञानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी। कलानिधि काव्यकला रसज्ञा रसशेवदी पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योति परं धाम परमाणु परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविवेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वन्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसावित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृति। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसू। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगाग्नि भवचक्रप्रवर्तिनी। छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिर्बुद्धाम वैभवा वर्णरूपिणी। जन्ममृत्युजरातप्त जनविश्रान्तिदायिनी सर्वोपनिषद् उद्घुष्टा शान्त्यातीतकलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलीतरङ्गिता कणत्कणकताटङ्का लीला विग्रहधारिणी। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामसुधाश्रुति। संसारपङ्कनिर्मग्न समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्मादराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वब्रह्मणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतनार्घ्यः समाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या धरस्मेरमुकाम्बुजा। कौलिनी केवलानर्घ्य कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। मनस्विनी मानवती महेशी मङ्गलाकृति। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परमोदा मनोन्मयी। व्योमकेशी विमान्तस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्च प्रेतमञ्चादिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरा सुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुककुसुमप्रज्ञा भाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ध्यानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्डेशी त्रिगुणाम्बा त्रिकोणगा अनगा अद्भुतचरित्रा वाञ्छितार्थप्रदायिनी अव्यासातिशयज्ञाता षड्वाधीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्य रूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललितासहस्रनामस्तोत्रकथनं सम्पूर्णम्। साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः।